मादर्नीलसरस्वती प्रणमदां सौभाग्यसम्बल्प्रदे प्रत्याहीडपदस्थिदे शिवसि स्मेराननाम्बोरुहे पुल्ले नीवरलो जलत्रययुगे कर्त्रीकपालोत्पले खड्गं चा त्वमेव शरणं स्वामीश्वरी माश्रये मा चामीश्वरि भक्तकल्पलिके सर्वार्थसिद्धिप्रदे गद्यप्राकृतपद्यजादरजना सर्वत्र सिद्धिप्रदे नीलेन्दीवरलो जनत्रययुधे कारुण्यवाराणि सौभाग्यामृदवर्षणेन कृपया सिञ्ज त्वमस्मादृशम् सर्वे गर्वसमूहपूरिदधनो सर्वादिवेषोज्ज्वले व्याघ्रत्वपरिमित सुन्दरगडि व्याधूदघण्टाङ्गिते सद्यकृत्तगलद्रज परिमिलन्मुण्डद्वयी मूर्ध्वज भीमे भयं नाशय मायानन्दविकाररूपललनाम् चन्द्रात्मिगे कुम्भट्कारमयि त्वमेव शरणं मन्त्रात्मिके मादृश मूर्तिस्ते जननि त्रिधामघटिता स्थूलादिसूक्ष्मापरा वेदानां न हि गोचरा कथमपि प्राप्तं स्वल्पादाम्बुजसेवया सुहृदिनो गच्छन्ति सायुज्यदा मुक्ता श्रीपरमेश्वरी विनयन ब्रह्मादिसाम्यात्मन संसाराम्बुधिमज्जने पडुतनुर्देवेन्द्रमुख्यान् सुरान् मादत्वत्पदसेवने हि विमुगो ो सेवदे। माधस्त्वपङ्गजद्वयरजो मुद्राङ्गगौडीरिण ते देवाजयसङ्गरे विजयिनो निशङ्गमङ्गे गदा देवोऽ मेलमयि दे। स्पर्धाम्बगन्द परे तत्तुल्यं नियतं यथा सुविरमि नाशं भ्रजन्ति स्वयं त्वन्नामस्मरणात् पलायनपरा द्रष्टुं च शक्तान ते भूतप्रेदभिषाच राक्षसगणा यक्षाश्च नागादिपा दैत्यावपुङ्गवाश्च ज व्याघ्रादिका जन्धव दागिन्या कुपितान्तकाश्च मनुजं मा दक्षणं भूतले लक्ष्मीसिद्धगणाश्च पादुगमुगा सिद्धास्तदा वारिण स्तम्भश्चाबीरणाङ्गणे गजगडा स्तम्भस्तदा मोहनम् माधस्त्वत्पदसेवया खलु नृणां सिद्ध्यन्दिते ते, ते गुणा कान्ति कान्तमनोभवस्य भवति क्षुद्रोऽपि वाचस्पदि ताराष्टगमिदं रम्यं भक्तिमान्यपडेन्नरः प्रात मध्याह्नकाले च नियदशुचि लभते कविदां दिव्यां सर्वशास्त्रार्थविद्भवेद् दि लक्ष्मीमनश्वरां प्राप्य भुक्त्वा भोगान् यथेप्सिदान् कीर्तिं कान्तिं च नैरुज्यं सर्वेषां प्रियतां प्रचेद् विज्ञादिं चापि लोकेषु प्राप्यान् मोक्षमाप्नुयात् श्रीमहादेवी